अथ राधाराणी स्तोत्रम्। श्रीनारायण उवाच। राधारासेश्वरी रास वासिनी रसिकेश्वरी, कृष्ण प्राणाधिका कृष्ण प्रिया कृष्णस्वरूपिणी, कृष्णवामाङ्गसम्भूता परमानन्दरूपिणी, कृष्णा वृन्दावने बृन्दावनविनोदिनी, चन्द्रावले चन्द्रकान्ता शरश्चन्द्रप्रभानना, नामान्येतानि साराणि तेषामभ्यन्तराणि च। राधेत्यैवं च संसिद्धौ राकारो दानवाचकः, स्वयं निर्वाणदात्री या सा राधा परिकीर्तिता। रासेश्वरस्य पत्नीयं तेन रासेश्वरी स्मृता, रासे च वासो यस्याश्च तेन सा रासवासिनी, सर्वासां रसिकानां च देवी नामीश्वरी परा, प्रवदन्ति पुरा सन्तस्तेन तां रसिकेश्वरीं, प्राणाधिका प्रेयसी सा कृष्णस्य परमात्मनः, कृष्णप्राणाधिका सा च कृष्णेन परिकीर्तिता, कृष्णस्यातिप्रिया कान्ता कृष्णो वास्याः प्रियः सदा, सर्वैर्देवगणैरुक्ता तेन कृष्णप्रिया स्मृता, कृष्णरूपं सन्निधातुं या शक्ता चावलीलया, सर्वांशैः कृष्णसदृशी तेन कृष्णस्वरूपिणी, वामाङ्गार्धेन कृष्णस्य या सम्भूता परा सती, कृष्णवामाङ्गसम्भूता तेन कृष्णेन कीर्तिता, परमानन्दराशिश्च स्वयं मूर्तिमती सती, श्रुतिभिः कीर्तिता तेन परमानन्दरूपिणी, कृषिमोक्षार्थवचनो न एवोत्कृष्टवाचकः, आकारो दातृवचनस्तेन कृष्णा प्रकीर्तिता, अस्ति वृन्दावनं यस्यास्तेन बृन्दावने स्मृता, बृन्दावनस्याधिदेवी तेन वाथ प्रकीर्तिता, सङ्घः सखीनां वृन्दः स्यादकारोऽप्यस्ति वाचकः, सखीवृन्दोऽस्ति यस्याश्च सा वृन्दा परिकीर्तिता, वृन्दावने विनोदश्च सोऽस्याह्यस्ति च तत्र वै, वेदा वदन्ति तां तेन वृन्दावनविनोदिनीं, नखचन्द्रावली वक्त्र चन्द्रोऽस्ति यत्र सन्ततं, तेन चन्द्रावली सा च कृष्णेन परिकीर्तिता, कान्तिरस्ति चन्द्रतुल्या सदा यस्या दिवानिशं, सा चन्द्रकान्ता हर्षेण हरिणा परिकीर्तिता, शरश्चन्द्रप्रभा यस्याश्चाननेऽस्ति दिवानिशं, मुनिना कीर्तिता तेन शरश्चन्द्रप्रभानना, इदं षोडशनामोक्तम् अर्थव्याख्यानसंयुतं, नारायणेन यद्दत्तं ब्रह्मणेनाभिपङ्कजे, ब्रह्मणा च पुरा दत्तं धर्माय जनकाय मे, धर्मेण कृपया दत्तं मह्यमादित्यपर्वणे, पुष्करे च महातीर्थे पुण्याहे देवसंसदि,
राधाप्रभावप्रस्तावे सुप्रसन्नेन चेतसा। इदं स्तोत्रं महापुण्यं तुभ्यं दत्तं मया मुने। निन्दकाया वैष्णवाय नादातव्यं महामुने। यावज्जीवमिदं स्तोत्रं त्रिसन्ध्यं यः पठेन्नरः राधामाधवयोः पाद पद्मे भक्तिर्भवेदिह। अन्ते लभेत्तयोर्दास्यं शश्वत्सहचरो भवेत्। अणिमादिकसिद्धिं च सम्प्राप्य नित्यविग्रहम्। व्रतदानोपवासैश्च सर्वैर्नियमपूर्वकैः चतुर्णां चैव वेदानां पाठैः सर्वार्थसंयुतैः सर्वेषां यज्ञतीर्थानां करणैर्विधिबोधितैः प्रदक्षिणेन भूमेश्च कृष्णाया एव सप्तधा शरणागतरक्षायाम् अज्ञानानां ज्ञानदानतः देवानां वैष्णवानां च दर्शनेनापि यत्फलं तदेव स्तोत्रपाठस्य कलां नार्हति षोडशीं। स्तोत्रस्यास्य प्रभावेण जीवन्मुक्तो भवेन्नरः। इति श्रीब्रह्मवैवर्तमहापुराणे श्रीनारायणकृत राधा षोडशनामस्तोत्रं सम्पूर्णम्।